अहं पट्टाभिरामावधानी। अहं संस्कृतभाषा माहात्म्यं विषये वक्ष्यामि। संस्कृतभाषा अस्माकं देशस्य प्राचीनतमा भाषा अस्ति। संस्कृतभाषा अस्माकं देशस्य केवलम् अस्माकं देशस्य भाषा नास्ति। एतद् भाषा संस्कृतभाषा सर्वप्रपञ्चैः प्रथमभाषा अस्ति इति वक्तुं शक्नुमः। संस्कृतभाषा मम निश्चयः अस्ति। संस्कृतभाषा वेदसहितं परब्रह्म इति दत्तवान् इति मम विश्वासः अस्ति। वेदाः प्रपञ्चेषु सर्वग्रन्थेषु प्रथमग्रन्थः अस्ति इति सर्वैः विश्वसनीय सन्ति। वेदाः महावैयाकरणः पाणिनेय मतानुसारं संस्कृतभाषा शिवस्य धर्मरुकध्वनेः प्रभवति इति अस्ति। तत् विषयं मम विश्वासः अस्ति। अपि केवलं भगवान् अपि संस्कृतभाषा दत्तवान् इति। संस्कृतभाषायां केवलं वेदाः नास्ति, अन्यतर बहु ग्रन्थानि सन्ति। वेदाः, वेदाङ्गाः, पुराणाः, स्मृति, श्रुति, अनेक तरह ग्रन्थाः अपि अस्ति। अस्माकं देशे महान् वैयाकरणाः सन्ति। संस्कृतभाषायां महावैयाकरणाः सन्ति, लक्षणकाराः सन्ति, पद्यकाराः सन्ति, गद्यकाराः सन्ति। अन्य बहुविध ग्रन्थेषु रचयिता अपि संस्कृतभाषायाम् अस्ति। संस्कृतभाषा संस्कृतभाषा आधुनिक वैज्ञानिक लिपिकारेषु विश्वासः अस्ति। अनुसारम् अपि संस्कृतभाषा भारोपीयभाषा मूलभाषा अस्ति। संस्कृतभाषा भारतदेशे मूलरूपतः अस्ति। अन्यदेशस्य भाषा किञ्चित् संकरं कृत्वा अन्यभाषारूपेण प्रचलति। भारतदेशाम् अपि इदानीं बहुभाषाः उद्भवन्ति। तेषां सर्वे भाषाः संस्कृतभाषा द्वारा प्रभवति। सर्वभाषाणां जननी अस्ति संस्कृतभाषा। आधुनिक वैज्ञानिक शास्त्रज्ञ अनुसारम् अपि संस्कृतभाषा संगणकेषु अपि बहु उपकारं भवति। संस्कृतभाषा प्रोग्रामिंग लेखितुं बहु सरला अस्ति इति वदन्ति। संस्कृतभाषा संस्कृतभाषा अस्माकं संस्कृति इति अहं वक्तुं शक्नोति। अन्यदेशेषु अन्यभाषा सर्वे लुप्तं भवति, परन्तु संस्कृतभाषा आदि वयं न जानामः, परन्तु अपि तु सर्वोत्कृष्टभाषारूपेण प्रचलति। संस्कृतभाषा केवलं न केवलम् आलङ्कारिकभाषा नास्ति। संस्कृतभाषा वैज्ञानिका अपि सन्ति। कणादः मुनिः अस्ति। वैशेषिक
वैशेषिकदर्शनानुसारं कणरूपं निर्वचनं कृतवान् अस्ति। जैमिनी जैमिनी अस्ति, वेदव्यासः वेदेषु भागं कृत्वा चतुर्वेदानां चतुर्विभाजनं कृत्वा अस्माकं दत्तवान् अस्ति। भारतीयदर्शनानां मूलम् अपि संस्कृतभाषायाः वेदग्रन्थेषु लभ्यते इति। संस्कृतभाषा एका न्यूनतमभाषा नास्ति। संस्कृतभाषा बृहत् भाषा अस्ति, सर्वैः उचितभाषा अस्ति। इदानीम् अपि संस्कृतभाषा वैज्ञानिकरूपेण अस्माकं जीवने प्रचलति। वयं सर्वे अपि संस्कृतभाषा रक्षणार्थं संस्कृतभाषा रक्षणं कर्तुं शक्नुमः। वयं सर्वे अपि संस्कृतभाषा किञ्चित् अधीते वयं सर्वे वयं सर्वे अपि संस्कृतभाषा विज्ञानः भवन्ति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।